श्रीमान् वेङ्कटनाथार्यः वितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा कृते। श्री विष्णुपुराणम् अंशम् 1 अध्यायम् 2। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। श्रीपराशर उवाच अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे नमो हिरण्यगर्भाय हरये शङ्कराय च वासुदेवाय ताराय सर्गस्थित्यन्तकारिणे एकान्येकस्वरूपाय स्थूलसूक्ष्मात्मने नमः अव्यक्तव्यक्तरूपाय विष्णवे मुक्तिहेतवे सर्गस्थितिविनाशानां जगतो यो जगन्मयः मूलभूतो नमस्तस्मै विष्णवे परमात्मने आधारभूतं विश्वस्याप्यनीयांसम् अनीयसां प्रणम्य सर्वभूतस्थम् अच्युतं पुरुषोत्तमम् ज्ञानस्वरूपमत्यन्तं निर्मलं परमार्थतः तं येवार्थस्वरूपेण भ्रान्तिदर्शनतः स्थितम् विष्णुं ग्रसिष्णुं विश्वस्य स्थितौ सर्गे तथा प्रभुं प्रणम्य जगतां ईशम् अजम् अक्षयमव्ययम् कथयामि यथा पूर्वं दक्षात्यैर्मुनिसत्तमैः पृष्टप्रोवाच भगवान् अब्जयोनिः पितामहः तैश्चोक्तं पुरुपुत्साथ भूभुजे नर्मदा तटे सारस्वताय तेनापि मह्यं सारस्वतेन च परपराणां परमः परमात्म आत्मसंस्थितः रूपवर्णादिनिर्देश विशेषण विवर्जितः अपक्षय विनाशाभ्यां परिणाम अर्ति जन्मभिः वर्जितः शक्यते वक्तुं यः सदास्तीति केवलम् सर्वत्रासौ समस्तं च वसत्यत्रेति वै यतः ततः स वासुदेवेति विद्वद्भिर्परिपठ्यते तद्ब्रह्म परमं नित्यम् अजम् अक्षयम् अव्ययम् एकस्वरूपं तु सदा हेयाभावाच्च निर्मलम् तदेव सर्वं येवैतत् व्यक्ताव्यक्तस्वरूपवत् तथा पुरुषरूपेण कालरूपेण च स्थितम् परस्य ब्रह्मणो रूपं पुरुषप्रथमं द्विज व्यक्ताव्यक्ते तदैवान्ये रूपे कालस्तथा परम् प्रधानपुरुषव्यक्त कालानां परमं हि यत् पश्यन्ति सूरयः शुद्धं तद्विष्णोर्परमं पदम् प्रधानपुरुषव्यक्त कालास्तु प्रविभागशः रूपाणि स्थितिसर्गान्त व्यक्तिसद्भावहेतवः व्यक्तं विष्णुस्तथा व्यक्तं पुरुषः काल एव च क्रीडतो बालकस्येव चेष्टां तस्य निशामय अव्यक्तं कारणं यत्तत् प्रधानं ऋषिछत्तमैः रोच्यते प्रकृतिः सूक्ष्मा नित्यं सदसदात्मकम् अक्षयं नान्यत् आधारम् अमेयम् अजरं ध्रुवं शब्दस्पर्शविहीनं तत् रूपादिभिरसंहितम् त्रिगुणं तत् जगद्योनिरनादि प्रभवाव्ययम् तेनाग्रे सर्वमेवासीत्
व्याप्तं वै प्रलयातनो वेदवादविधो विद्वन् नियता ब्रह्मवादिनः पठन्ति चैतमेवात्तं प्रधानप्रतिपादकम् नाभो न रात्रिर्न नभो न भूमिः नासीत्तमो ज्योतिरभूच्च नान्यत् श्रोत्रादिपुत्यानुबललभ्यमेकम् प्राधानिकं ब्रह्म पुमान् तदासीत् विष्णोस्वरूपात् परदोदिते द्वे रूपे प्रधानं पुरुषश्च विप्र तस्यैव तेन्येन कृते वियुक्ते रूपान्तरं तद्विच कालसंयम् प्रकृतौ संस्थितं व्यक्तम् अतीतप्रलये तु यत् तस्मात् प्राकृतसंयोऽयम् उच्यते प्रतिसञ्चरः अनादिर्भगवान् कालो नान्तोऽस्य द्विज विद्यते अव्युच्छिन्नास्तदस्त्वेते सर्गस्तिध्यन्तसंयमाः गुणसाम्ये ततस्तस्मिन् पृथक् पुंसि व्यवस्थिते कालस्वरूपं तद्विष्णोर्मैत्रेय परिवर्तते तदस्तु तत्परं ब्रह्म परमात्मा जगन्मयः सर्वगः सर्वभूतेश सर्वात्मा परमेश्वरः प्रधानपुरुषौ चापि प्रविश्यात्मेच्छया हरिः शोभयामास सम्प्राप्ते सर्गकाले व्ययाव्ययौ यदा सन्निधिमात्रेण गन्तक्षोभाय जायते मनसो नोपकर्तृत्वात् तथासौ परमेश्वरः स एव शोभको ब्रह्मन् क्षोभ्यश्च पुरुषोत्तमः ससङ्कोच विकासाभ्यां प्रधानत्वेऽपि च स्थितः विकासानुस्वरूपैश्च ब्रह्मरूपादिभिस्तथा व्यक्तस्वरूपश्च तथा विष्णुः सर्वेश्वरेश्वरः गुणसाम्यात् ततस्तस्मात् क्षेत्रज्ञातिष्ठितान् मुने गुणव्यञ्जनसम्भूतिर् सर्गकाले द्विजोत्तम प्रधानतत्त्वमुद्भूतं महान्तं तत्समावृणोत् सात्विको राजसश्चैव तामसश्च त्रिधा महान् प्रधानतत्त्वेन समं त्वचाबीजम् इवावृतं वैकारिकस्तैजसश्च भूतादिश्चैव तामसः त्रिविधोऽयम् अहङ्कारो महत्तत्त्वात् अजायत भूतेन्द्रियाणां हेतुः स त्रिगुणत्वान् महामुने यथा प्रधानेन महान् महता सततावृतः भूतादिस्तु विकुर्वाण शब्दतन्मात्रकं ततः ससर्ज शब्दतन्मात्रात् आकाशं शब्दलक्षणम् शब्दमात्रं तथाकाशं भूतादिर्स समावृणोत् आकाशस्तु विकुर्वाणः स्पर्शमात्रं ससर्जः फलवान् अभवत् वायुः तस्य स्पर्शो गुणो मतः आकाशं शब्दमात्रं तु स्पर्शमात्रं समावृणोत् तथो वायुर्विकुर्वाणो रूपमात्रं ससर्जः ज्योतिरुत्पद्यते वायोस्तद्रूपगुणमुच्यते स्पर्शमात्रं तु वै वायु रूपमात्रं समावृणोत् ज्योतिश्चापि विकुर्वाणं रसमात्रं ससर्जः सम्भवन्ति तथोऽम्बांसि रसाधाराणि तानि च रसमात्राणि चाम्बांसि रूपमात्रं समावृणोत् विकुर्वाणानि चाम्बांसि गन्धमात्रं ससर्जिरे सङ्घातो जायते तस्मात् तस्य घन्तो गुणो मतः तस्मिन् तु तन्मात्रं तेन तन्मात्रता स्मृता अन्मात्राण्यविशेषाणि अविशेषास्ततो हि ते न शान्तानापि घोरास्ते न मूढाश्चाविशेषिणः भूततन्मात्रसर्गोऽयम् अहङ्कारात् तु तामसात्
तैजसानीन्द्रियाण्याहुर्देवा वैखारिका दश एकादशं मनश्चात्र देवा वैखारिका स्मृताः चक्षुर्नासिका जिह्वा श्रोत्रम् अत्र च पञ्चमम् शब्दादीनाम् अवाप्यर्थम् बुद्धियुक्तानि वै द्विज पायूपस्थौ करौ पाथौ वाक्च मैत्रेय पञ्चमी विसर्गशिल्पगत्युक्ति कर्म तेषां च कथ्यते आकाशवायुतेजांसि सलिलं पृथिवी तथा शब्दादिभिर्गुणैर्ब्रह्मन् संयुक्तान्युत्तरोत्तरैः शान्ताघोराश्च मूढाश्च विशेषास्तेन ते स्मृताः नानावीर्या पृथग्भूतास्ततस्ते संहतिं विना नाशक्नुवन् प्रजाः स्रष्टुम् असमागम्य कृत्स्नसः समेत्यान्योन्यसंयोगम् परस्परसमाश्रयाः एकसङ्घातलक्ष्याश्च सम्प्राप्यैकम् अशेषतः पुरुषाधिष्ठितत्वाश्च प्रधानानुग्रहेण च महदाध्या विशेषान्ता ह्यण्डम् उद्पादयन्ति ते तत्क्रमेण विवृतं सत् जलबुद्बुदवत्समम् भूदेभ्योऽण्डम् महाबुद्धे महत्तत्मुदकेशयम् प्राकृतम् ब्रह्मरूपस्य विष्णोर्स्थानम् अनुत्तमम् तत्राव्यक्तस्वरूपोऽसौ व्यक्तरूपो जगत्पतिः विष्णुर्ब्रह्मस्वरूपेण स्वयं एव व्यवस्थितः मेरुर्उल्भम् अभूतस्य जरायुश्च महीधराः गर्भोदकम् समुद्राश्च तस्यासन् सुमहात्मनः साद्रीद्वीपसमुद्राश्च सज्ज्योतिर्लोकसङ्ग्रहः तस्मिन् अण्डे भवद्विप्र स देवासुरमानुषः वारिवह्न्यनिलाकाशैस्ततो भूतादिना बहिः वृतं दशगुणैरण्डम् भूताधिर्महता तथा अव्यक्तेनावृतो ब्रह्मन् तैः सर्वैर्सहितो महान् येभिरावरणैरण्डम् शब्दभिर्प्राकृतैर्वृतम् नारिकेलफलस्यान्तर्बीजम् पाह्यधलैरिव सुषण्ड्रजो गुणम् तत्र स्वयं विश्वेश्वरो हरिः ब्रह्मा भूत्वास्य जगतो विसृष्टौ सम्प्रवर्तते सृष्टं च पाद्यनुयुगम् यावत् कल्पविकल्पना सत्त्वभृत् भगवान् विष्णुर् अप्रमेय पराक्रमः तमोद्रेकी च कल्पान्ते रुद्ररूपी जनार्दनः मैत्रेया किल भूतानि भक्षयत्यति दारुणः भक्षयित्वा च भूतानि जगत्येकार्णवीकृते नागपर्यङ्कशयने शेते च परमेश्वरः प्रबुद्धश्च पुनः सृष्टिम् करोति ब्रह्मरूपदृक् सृष्टिस्थित्यन्तकरणीम् ब्रह्म विष्णु शिवात्मिकाम् ससंज्ञां याति भगवान् एक एव जनार्दनः स्रष्टा सृजति चात्मानम् विष्णुः पाल्यं च पाति च उपसंह्रियते शान्ते तं भर्ता च स्वयं प्रभुः पृथिव्यापस्तथा तेजो वायुराकाश एव च सर्वेन्द्रियान्तःकरणम् पुरुषाख्यं हि यज्जगत् स एव सर्वभूतात्मा विश्वरूपो यतोऽव्ययः सर्गादिकं तु तस्यैव भूतस्थम् उपकारकम् स एव सृज्य स च सर्गकर्ता स एव पात्यक्ति च पाल्यते च ब्रह्माद्यवस्थाभिरशेषमूर्तिः विष्णुर्वरिष्ठो वरदो वरेण्यः स एव सृज्य स च सर्गकर्ता
स एव पात्यत्ति च पाल्यते च ब्रह्माद्यवस्थाभिरशेषमूर्तिः विष्णुर्वरिष्ठो वरदो वरेण्यः इति श्रीविष्णुपुराणे प्रथम अंशे द्वितीयोऽध्यायः सम्पूर्णम्। सर्वत्र गोविन्द नाम संकीर्तनम्। गोविन्द गोविन्द। श्रीहर्ये नमः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।